శ్రీమద్భాగవత మహాపురాణం ప్రథమస్కందం 18వ అధ్యాయం అష్టాదశోऽధ్యాయం సూత ఉవాచ యో వై ద్రౌణ్యస్త్ర విప్లుష్టో న మాతురుదరే మృతః అనుగ్రహాద్ భగవతః కృష్ణస్యాద్భుతకర్మణః బ్రహ్మకోపోత్థితాద్యస్తు తక్షకాత్ ప్రాణవిప్లవాత్ న సమ్మోహోరుభయాత్ భగవత్యర్పితాశయః ఉత్సృజ్య సర్వతః సంగం విజ్ఞాతాజితసంస్థితిః వైయాసకేర్జహౌ శిష్యో గంగాయాం స్వం కలేవరం నోత్తమశ్లోకవార్తానాం జుషతాం తత్కథామృతం స్యాత్ సంభ్రమోऽन्तకాలేऽపి స్మరతాం తత్పదాంబుజం తావత్ కలిర్న ప్రభవేత్ ప్రవిష్టోపీహ సర్వతః యావదీశో మహానుర్వ్యాం ఆభిమన్యవయేకరాట్ యస్మిన్నహనియర్హ్యేవ భగవాన్ ఉత్ససర్జగాం తదైవేహానువృత్తోऽసౌ అధర్మప్రభవః కలిః నానుద్వేష్టి కలిం సమ్రాట్ సారంగైవ సారభుక్ కుశలాన్యాశు సిద్ధ్యంతి నేతరాణి కృతాని యత్ కిం ను బాలేషు శూరేణ కలినా ధీరభీరుణా అప్రమత్తః ప్రమత్తేషు యో వృకో నృషు వర్తతే ఉపవర్ణితమేతద్వః పుణ్యం పారీక్షితం మయా వాసుదేవ కథోపేతం ఆఖ్యానం యదపృచ్ఛత యాయాః కథా భగవతః కథనీయోరుకర్మణః గుణకర్మాశ్రయాః పుంభిః సంసేవ్యాస్తా బుభూషుభిః ఋషయవూచుః సూతజీవసమాः సౌమ్య శాశ్వతీర్విశదం యశః యస్త్వం శంససి కృష్ణస్య మర్త్యానామమృతం హినః కర్మణ్యస్మిన్ననాశ్వాసే ధూమధూమ్రాత్మనాం భవాన్ ఆపాయయతి గోవింద పాదపద్మాసవం మధు తులయామలవేనాపి న స్వర్గం నా పునర్భవం భగవత్సంగిసంగస్య మర్త్యానాం కిముతాశిషః కో నామ తృప్యేద్రసవిత్కథాయాం మహత్తమైకాంతపరాయణస్య నాంతం గుణానామగుణస్య జగ్ముః యోగేశ్వరాయే భవపాద్మముఖ్యాః తన్నో భవాన్ వై భగవత్ప్రధానో మహత్తమైకాంతపరాయణస్య హరేరుదారం చరితం విశుద్ధం శుశ్రూషతాం నో వితనోతు విద్వన్ స వై మహాభాగవతః పరీక్షిత్ येनापवर्गाख्यमदभ्रबुद्धिः ज्ञानेन वैयासकिशब्दितेन भेजे खगेन्द्रध्वजपादमूलं तन्नः परं पुण्यमसंवृतार्थम् आख्यानमद्यद्भुतयोगनिष्ठम् आख्याह्यनन्ताचरितोपपन्नं पारीक्षितं भागवताभिरामम् सूत उवाच अहो वयं जन्मभृतोऽद्यः स्म वृद्धानुवृत्त्यापि विलोमजाताः दौष्कुल्यमाधिं विध्नोति शीघ्रं महत्तमानामभिधानयोगः कुतः पुनर्गृणतो नाम तस्य महत्तमैकान्तपरायणस्य योऽनन्तशक्तिर्भगवाननन्तो महद्गुणत्वात्यमनन्तमाहुः एतावतालं ननु सूचितेन गुणैरसाम्यानतिशायनस्य हित्वेतरान् प्रार्थयतो विभूतिः यस्याङ्घ्रिरेणुं जुषतेन भीप्सोः अथापि यत्पादनखावसृष्टं जगद्विरिञ्चोपहृतार्हणाम्बः शेषं पुनात्यन्यतमो मुकुन्दात् को नाम लोके भगवत्पदार्थः यत्रानुरक्ताः सहसैव धीरा व्यपोह्य देहादिषु सङ्गमूढं व्रजन्ति तत्पारमहंस्यमन्त्यं यस्मिन्नहिंसोपशमस्वधर्मः अहं हि पृष्टोर्यमणो भवद्भिः आचक्ष आत्मावगमोऽत्र यावान् नभः पतन्त्यात्मसमं पतत्रिणः तथा समं विष्णुगतिं विपश्चितः एकदा धनुरुद्यम्य विचरन् मृगयां वने मृगाननुगतः श्रान्तः
क्षुधितस्तृषितो भृशं जलाशयमचक्षाणः प्रविवेशतमाश्रमं ददर्श मुनिमासीनं शान्तं मीलितलोचनं प्रतिरुद्धेन्द्रियप्राणमनोबुद्धिमुपारतं स्थानत्रयात् परं प्राप्तं ब्रह्मभूतमविक्रियं विप्रकीर्णजटाच्छन्नं रौरवेणाजिनेन च विशुष्यत्तालुरुदकं तथा भूतमयाचत अलब्धतृणभूम्यादिः असम्प्राप्तार्घ्यसूनृतः अवज्ञातमिवात्मानं मन्यमानश्चुकोपः अभूतपूर्वः सहसा क्षुत्रुभ्याम् अर्दितात्मनः ब्राह्मणं प्रत्यभूद्ब्रह्मन् मत्सरो मन्युरेव च स तु ब्रह्मर्षेरंसे गतासुम् उरगं वृषा विनिर्गच्छन् धनुष्कोट्या निधाय पुरमागमत् एष किं निभृताशेष करणो मीलिते क्षणः मृषा समाधिराहोस्वित् किं नु स्यात् क्षत्रबन्धुभिः तस्य पुत्रोऽति तेजस्वी विहरन् बालकोर्भकैः राज्ञाघं प्रापितं तातं श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मः पालानां पीव्नां बलिभुजामिव स्वामिन्यघं यद्दासानां द्वारपानां शुनामिव ब्राह्मणैः क्षत्रबन्धुर्हि द्वारपालो निरूपितः स कथं तद्गृहे द्वास्थः स भाण्डं भोक्तुमर्हति कृष्णे गते भगवति शास्त्यर्युत्पथगामिनां तद्भिन्नसेतूनद्याहं शास्मि पश्यत मे बलम् इत्युक्त्वा रोषतां राक्षो वयस्यान् ऋषिबालकः कौशिक्याप उपस्पृश्य वाग्वज्रं विससर्जः इति लङ्घितमर्यादं तक्षकः सप्तमेहनि दंक्ष्यति स्म कुलाङ्गारं चोदितो मे ततद्रुहम् ततोऽभ्येत्याश्रमं बालो गले सर्पकलेवरं पितरं वीक्ष्य दुःखार्तो मुक्तकण्ठोरुरोदः स वा आङ्गिरसो ब्रह्मन् श्रुत्वा सुतविलापनम् उन्मील्य शनकैर्नेत्रे दृष्ट्वा स्वांसे मृतोरगं विसृज्य पुत्रं पप्रच्छ वत्स कस्माद्धिरोदिषि केन वा ते अपकृतम् इत्युक्तः स न्यवेदयत् निशम्य शप्तं मतदर्हं नरेन्द्रं स ब्राह्मणो नात्मजमभ्यनन्दत् अहो बतां हो महदज्ञते कृतम् अल्पीयसि द्रोह उरुर्दमोद्धृतः न वै नृभिर्नरदेवं पराख्यं सम्मातुमर्हस्य विपक्वबुद्धे यत्तेजसा दुर्विषहेण गुप्ता विन्दन्ति भद्राण्यकुतो भयाः प्रजाः अलक्ष्यमाणे नरदेवनाम्नि रथाङ्गपाणावयमङ्गलोकः तदा हि चौरप्रचुरो विनङ्क्ष्यति अरक्ष्यमाणो विवरूथवत्क्षणात् तदद्य नः पापमुपैत्यनन्वयम् यन्नष्टनाथस्य वसोर्विलुम्पकात् परस्परं घ्नन्ति शपन्ति वृञ्जते पशून् स्त्रियोऽर्थान् पुरुदस्य वो जनाः तदार्यधर्मश्च विलीयते नृणां वर्णाश्रमाचारयुतस्त्रयीमयः ततोऽर्थकामाभिनिवेशितात्मनां शूनां कपीनामिव वर्णसङ्करः धर्मपालो नरपतिः स तु सम्राट् बृहच्छ्रवाः साक्षान्महाभागवतो राजर्षिर्हयमेधयाट् क्षुत्रुश्रमयुतो दीनो नैवास्माच्चापमर्हति अपापेषु स्वभृत्येषु बालेनापक्वबुद्धिना पापं कृतं तद्भगवान् सर्वात्मा क्षन्तुमर्हति तिरस्कृता विप्रलब्धाः शप्ताः क्षिप्ता हताः अपि नास्य तत्प्रतिकुर्वन्ति तद्भक्ताः प्रभवोऽपि हि इति पुत्रकृताघेन सोऽनुतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवाघं तदचिन्तयत् प्रायशः साधवो लोके
परैर्द्वन्द्वेषु योजिताः न व्यथन्ति न हृष्यन्ति यत आत्मा गुणाश्रयः। ॐ तत्सत् इति श्रीमद्भागवते महापुराणे प्रथमस्कन्धे विप्रशापोपलम्बनं नाम 18 अध्यायः।